ॐ नमो भगवते वासुदेवाय। ॐ नमो नारायणाय। श्रीमन्नारायणीयं दशकं 20 श्लोका 10। शयुव्रतं शयुव्रतं गोमृगकाकचर्यां गोमृगकाकचर्यां शयुव्रतं गोमृगकाकचर्यां शयुव्रतं गोमृगकाकचर्यां चिरं चरन् आप्य परं स्वरूपम् आप्य परं स्वरूपम् चिरं चरन्नाप्य परं स्वरूपम् चिरं चरन्नाप्य परं स्वरूपम् शयुव्रतं गोमृगकाकचर्यां चिरं चरन्नाप्य परं स्वरूपम् शयुव्रतं गोमृगकाकचर्यां चिरं चरन्नाप्य परं स्वरूपम् दवाहृत अङ्गः दवाहृताङ्गः दवाहृताङ्गः कुटकाचले त्वं दवाहृताङ्गः कुटकाचले त्वं दवाहृताङ्गः कुटकाचले त्वं तापान् मम अपाकुरु वातनाथ तापान् ममापाकुरु वातनाथ दवाहृताङ्गकुटकाचले त्वं तापान् ममापाकुरु वातनाथ दवाहृताङ्गकुटकाचले त्वं तापान् ममापाकुरु वातनाथ शयुव्रतं गोमृगकाकचर्यां चिरं चरन्नाप्य परं स्वरूपम् दवाहृताङ्गः कुटकाचले त्वं तापान् ममापाकुरु वातनाथ शयुव्रतं गोमृगकाकचर्यां चिरं चरन्नाप्य परं स्वरूपम् दवाहृताङ्गकुटकाचले त्वं तापान् ममापाकुरु वातनाथ शयुव्रतं गोमृगकाकचर्यां चिरं चरन्नाप्य परं स्वरूपम् दवाहृताङ्गः कुटकाचले त्वं तापान् ममापाकुरु वातनाथ शयुव्रतं गोमृगकाकचर्यां चिरं चरन्नाप्य परं स्वरूपम् दवाहृताङ्गः कुटकाचले त्वं तापान् ममापाकुरु वातनाथ।